अथ मध्वश्लोकः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः। यस्यास्य कमलकलितं वाङ्मयामृतं जगत्पिबति। भवति यतनुभावादेतमुकोऽपि वाग्मी। जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः। सकलवचनचेतो देवता भारतीशा। मम वचसि निधत्तां सन्निधिं मानसे च। प्रथमो हनुमन्नाम द्वितीयो भीम एव च। पूर्णप्रज्ञस्तृतीयस्तो भगवत्कार्यसाधकः। लसतु श्रीमदानन्दतीर्थेन्दुर्नो हृदयाम्बरे। यद्वश्चन्द्रिका स्वान्तस्तं तापं विनिकृन्तति। अभ्रमं भङ्गरहितम् अजडं विमलं सदा। आनन्दतीर्थमतुलं भजे तापत्रयापहम्। यो विप्रलम्भं विपरीतमतिप्रभूतान् वान्तानिरस्य कृतवान् भुवि तत्त्ववादम्। सर्वेश्वरो हरिरिति प्रतिपादयन्तम् आनन्दतीर्थमुनिवर्यम् अहं नमामि। पृथ्वीमण्डलमध्यस्थाः पूर्णबोधमतानुगाः वैष्णवा विष्णुहृदयस्था नमस्ते गुरून्मम। नमस्ते प्राणेश प्रणतविभवाय निगमाहनाय नमः। स्वामिन् रामप्रियतम हनूमन् गुरुगुणा। नमस्तुभ्यं भीमप्रबलतम कृष्णेष्ट भगवन्नमः। श्रीमन्मध्वप्रदृश सुदृशन्नो जय जय। व्यासाय भवनाशाय श्रीशाय गुणराशये। हृद्याय शुद्धविद्याय मध्वाय च नमो नमः।